भगवन् सर्वभूतात्मन् सर्वभूतेषु वै भवान् परमात्मस्वरूपेण स्थितं वेद्मि तदव्ययम् क्षेत्रेषु येषु येषु त्वं चिन्तनीयो मया च्युता चेतसः प्रणिधानार्थं तन्माख्यातुमर्हसि यत्र यत्र च यन्नाम प्रीतये भवत प्रसाद सुमुखो नाथ तन्ममाशेषतो वद श्रीभगवानुवाच सर्वकः सर्वभूतोऽहं न हि किञ्चिद् विना चराचरे जगत्यस्मिन् विद्यते कुरु सत्तमा तथापि येषु स्थानेषु चिन्तनीयोऽहमद्युना स्तोतव्यो नामभिन्यैस्तु श्रूयतां तद्वदामि ते पुष्करे पुण्डरीकाक्षं च गदाधरं लोहदण्डे तथा विष्णुं स्तुवं स्तरति दुष्कृतम् राघवं चित्रकूटे तु प्रभासे दैत्यसूदनं वृन्दावने च गोविन्दम् मास्तु वन् पुण्यभाग्भवेत् जयं जयन्त्या तद्वच्च जयतं हस्तिनापुरे पुरे वराहं कर्दमालेतु काश्मीरे चक्रपाणिनम् जनार्दनं च कुब्जाम्रे च केशवं कुब्जके श्रीधरं तत्त्वत् गङ्गाद्वारो सुरोत्तमम् सालग्रामे हरिं गोवर्धनाचले ारके च दुर्बाहुं शङ्खोद्धारे च शङ्खिनं वामनञ्च कुरुक्षेत्रे यमुनायां त्रिविक्रमं विश्वेश्वरं तथा शोणे कपिलं पूर्वसागरे श्वेतद्वीपपतिं चापि गङ्गासागरसङ्गमे भूधरं देविका नद्यां प्रयागे चैव माधवम् नरनारायणाख्यां च तथा बदरिकाश्रयमे समुद्रे दक्षिणे स्तव्यम् पद्मनाभेति पाल्गुना द्वारकायां तथा कृष्णं स्तुवं स्तरति दुर्गतिम् रामनाथं महेन्द्राद्रौ ऋषिकेशं तथा द्ुदे विश्वरूपं हिमाचले नृसिंहो कृतसौ चेतु पिपाशायं विजप्रियं नैमिषे यज्ञपुरुषं जम्बूमार्गे तथा अनन्तं सैन्धवारण्ये दण्डके सारङ्गधारिणम् उत्पलावर्तके सौरिं नर्मदायां श्रियपतिं दामोदरं दैवतके नन्दायां चैव सिन्धुसागरसङ्गमे सह्याद्रौ देवदेवेशं वैकुण्ठं वने सर्वपापहरं विन्ध्ये चोड्रेषु पुरुषोत्तमं हृदये चापि कौन्तेय परमात्मानमात्मनः वटे वटे वैश्रवणं चत्वरे चत्वरे शिवम् पर्वते पर्वते रामम् सर्वत्र मधुसूदनम् नरं भूमौ तथा नोम्मि कौन्तेयगरुडद्वयं वासुदेवं च सर्वत्र संस्मरे ज्योतिषाम्पतिम् अत्ययन् प्रणमन्स्तुन्वन् संस्मरंश्च धनञ्जया एते श्वेतानि नामानि नरपात्रमुच्यते स्थाने श्वेतेषु मन्नाम्ना मेतेषां प्रणये नरः द्विजानां प्रीणनं कृत्वा स्वर्गलोके महीयते नामान्येतानि कौन्तेय स्थानान्येतानि चात्मवान् जपन्म पञ्च पञ्चाशासन्धम् मत्परायणः त्रीणि जन्मानि यत्पापं चावस्तात्रियते कृतम् त्रीणि जन्मानि यत्पापं चावस्ताकृतये कृतं, चावस्ता कृतं। तक्षालयत्य सन्दिग्धम् जायते च सताङ्कुले వికాం వాజపేర్ దివా రాత్రుత్తు పామో నర జప్త్యేత సకృత్యా సమన్వితం మోచయంతి నరం పాపాత్రీవ దినికృత मोचयन्ति नरं पापाद्य तत्रैव दिने कृतं धन्यं <laughs> आयुष्यं येयं कुरुकुलो ग्रहानुकूलतां चैव करोत्यासु न संशयः उपोषितो मत्परमः स्थानेष्वेतेषु मानवः कृतायतनवासश्च प्राप्नोत्यमभिमतं फलम् उत्क्रान्तिरप्यशेषु स्थानेष्वेतेषु सस्यसे अन्यस्थानाक्षतगुणे मेतश्वनसि नादिकं यस्तु मत्परमःकालं करोत्येतेषु मानवः देवानामापि पूज्योऽसौ मम लोके महीयते स्थानेष्वदैतेषु च ये वसन्ति सम्पूजयन्ते मम सर्वकालम् तदेह चान्ते त्रिधवं प्रयान्ति नाकञ्चलोकं समाप्नुवन्ति अर्जुनमुवाच भगवन् सर्वभूतात्मन् सर्वभूतेषु वै भवान् परमात्मस्वरूपेण स्थितं वेद्मि तदव्ययम् क्षेत्रेषु येषु येषु त्वं चिन्तनीयो मया च्युता चेतसः प्रणिधानार्थं यत्र यत्र च यन्नाम प्रीतये भवत स्तुतौ प्रसादसुमुखो नाथ तन्ममाशेषतो वदा श्रीभगवानुवाच सर्वगः सर्वभूतोऽहं न हि किञ्चिद् विना चराचरे जगत्यस्मिन् विद्यते कुरु सत्तमा तथापि येषु स्थानेषु चिन्तनीयोऽहमजुना स्तोतव्यो नामभिन्यैस्तु श्रूयतां तद्वदामि ते पुष्करे पुण्डरीकाक्षं गयायाञ्च गदाधरं लोहदण्डे तथा विष्णुम् ं स्तरति दुष्कृतं राघवं चित्रकूटे तु प्रभासे दैत्यसूदनं वृन्दावने च गोविन्दं मास्तु वन् पुण्यभाग्भवेत् जयं जयन्त्या तद्वच्च जयतं हस्तिनापुरे वराहं कर्दमालेतु काश्मीरे चक्रपाणिनम् जनार्दनं च कुब्जाम्रे च केशवं कुब्जके श्रीधरम् तत्पत् गङ्गाद्वारो सुरोत्तमम् सालग्रामे हरिं हरिङ्गोवर्धनाचरे पिण्डारके च दुर्बाहुं शङ्खोद्धारे च शङ्खिनम् च कुरुक्षेत्रे यमुनायां त्रिविक्रमं विश्वेश्वरं तथा शोणे कपिलं पूर्वसागरे श्वेतद्वीपपतिं चापि गङ्गासागरसङ्गमे भूधरं देविका नद्यां प्रयागे चैव माधवम् नरनारायणाख्यां च तथा बदरिकाश्रयमे समुद्रे दक्षिणेस्तव्यं पद्मनाभेति पाल्गुना द्वारकायां तथा कृष्णं स्तुवं स्तरति दुर्गतिम् रामनाथं महेन्द्राद्रौ कृषिकेशं तथाभुदे अश्वतिदेहयग्रीवं विश्वरूपं हिमाचले नृसिंहौ कृतसौचेतु पिपाशायं विजप्रियम् नैमिषे यज्ञपुरुषं जम्बूमार्गे तथा अनन्तं सैन्धवारण्ये दण्डके सारङ्गधारिणम् उत्पलावर्तके सौरिं नर्मदायां श्रियपतिं दामोदरं दैवतके सर्वयोगेश्वरं चैव सिन्धुसागरसङ्गमे सह्याद्रौ देवदेवेशं वैकुण्ठं मादवेवने सर्वपापहरं विन्ध्ये चोड्रेषु पुरुषोत्तमं हृदये चापि कौन्तेय परमात्मानमात्मनः वटे वटे वैश्रवणं चत्वरे चत्वरे शिवं पर्वते पर्वते रामम् सर्वत्र मधुसूदनम् नरं भूमौ तथां नोम्मि कौन्तेयगरुडद्वयं वासुदेवं च सर्वत्र संस्मरे ज्योतिषाम्पतिम् अत्ययन् प्रणमन्स्तुन्वन् संस्मरंश्च धनञ्जया एते श्वेतानि नामानि नरपात्रमुच्यते स्थाने श्वेतेषु मन्नाम्ना प्रणये नरः द्विजानां प्रीडनं कृत्वा स्वर्गलोके महीयते नामान्येतानि कौन्तेय स्थानान्येतानि चात्मवान् जपन्मयि पञ्चपञ्चाश त्रिसन्ध्यं मत्परायणः <tries> त्रीणि जन्मानि यत्पापं चावस्थात्रियते कृतम् त्रीणि जन्मानि यत्पापं चावस्तात्रितये कृतं तक्षालयत्य जायते च सताङ्कुले द्विकालं वाजपेन्नेव दिवारात्रौ च यत्कृतं तस्माद् विमुच्यते पापात् सद्भावपरमो नरः जप्तान्येतानि कौन्तेय सकृच्च दासमन्वितं मोचयन्ति नरं पापाद्य त्रैत्रैव त्रै दिने कृतम् मोचयन्ति नरं पापाद्य तत्रैव दिने कृतम् धन्यं यशस्यम् आयुष्यं येयं कुरुकुलो द्वः चैव करोद्यासु न संशयः कुपोषितो मत्परमः स्थाने मानवः कृतायतनवासश्च प्राप्नोत्यमभिमतं फलम् उत्क्रान्तिरप्यशेषु स्थाने सस्यसे अन्यस्थानात्यतग्ने मेतस्वनशिनादिकं यस्तु मत्परमः कालं करोत्येतेषु मानवः देवानामापि पूज्योऽसौ मम लोके महीयते स्थानेष्वदैतेषु च एव सन्ति सम्पूजयन्ते मम सर्वकालम् तदेह चान्ते त्रिधवं प्रयान्ति नाकञ्चलोकं समाप्नुवन्ति इति श्रीविष्णुधर्मोत्तरे तृतीयखण्डे मार्कण्डेयभज्रसंवादे अर्जुनं प्रतिकृष्णोपदेशे स्थानविशेषकीर्तनमहात्म्यवर्णनो नाम पञ्चविंशत्युत्तरशततमो जायः सम्पूर्णम्